द्वितीयदशकः हयग्रीवकथा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। रणेषु दैत्येषु हतेषु देवाः पुरा प्रहृष्टा सहदातृशर्वाः ईयक्षवो यज्ञपतिं विनीताः प्रपेदिरे विष्णुमनन्तवीर्यम्। दृष्ट्वा च निद्रावशगं प्रभुं तम् अधिज्य चापाग्रसमर्पितास्यम् आश्चर्यमापुर्विबुधा न कोऽपि प्राबोधयत्तं खलु पापभीत्या। हरेस्तदानीमजसृष्टवम्र्या मुखार्पणा कुञ्चितचापमौर्वी भग्नादनोश्चार्जवमापसद्यः तेनाभवत्सोऽपि निकृत्तकण्ठः। कायाच्चिरस्तुत्पतितं मुरारेः पश्यत्सु देवेषु पपातसिन्धौ चेतःसुराणां कदने निमग्नं हाहेति शब्दस्सु महानभूच्च। किमत्र कृत्यं पतिते हरौ नः कुर्मः कथं वेति मिथो ब्रुवाणान्। देवान् विधाताः भवेन्न कार्यम् अकारणं दैवमहो बलीयः। ध्यायेत देवीं करुणार्द्रचित्तां ब्रह्माण्डसृष्ट्यादिकहेतुभूतां सर्वाणि कार्याणि विधास्यते नः सा सर्वशक्ता सगुणा गुणा च। इत्यूचुषः प्रेरणया विधातुः त्वामेव वेदानुनुवुः सुराश्च। दिवि स्थिता देवगणांस्त्वमाथ भद्रं भवेत्वो हरिणेदृशेन। दैत्यो हयग्रीव इति प्रसिद्धो मयैव दत्तेन वरेण वीरः। वेदान्मुनींश्चापि हयास्य मात्र वध्यो भृशं पीडयति प्रभावात्। दैवेन कृतं हरिशीर्षमद्य संयोज्यतां वाजिशिरोऽस्य काये। ततो हयग्रीवतया मुरारिः दैत्यं हयग्रीवमरं निहन्ता। त्वमेव मुक्त्वा सदयं तिरोधाः त्वष्ट्राकबन्धेष्वशिरो मुरारेः। संयोजितं पश्यति देवसङ्घे हयानन श्रीहरिरुत्थितोऽभूत्। दैत्यं हयग्रीवमहं हयास्यो रणे मुरारिस्त्वदनुग्रहेण। सदा जगन्मङ्गलदे त्वदीयाः पतन्तु मे मूर्ध्नि कृपाकटाक्षाः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ॐ श्रीमात्रे नमः।